Call. Are you ready to offer your Samarpana to Sri Datta Prabhu? Yes, every single one of you is ready. And today on this floor we have 1,000 memorizers and fluent readers combined from batch 10. And supporting them, we have all of you watching online, all of you who are present here today, all of the memorizers and fluent readers of batch 10. Welcome to the Gita Mahayajna Sampurna Bhagavad Gita Parayana for 2025. Srimad Bhagavad Gita, the Song of God, was bestowed by Sri Krishna Bhagavan in the midst of the vastest and most divisive war of its time on the sprawling battlefield in Kurukshetra. A war between kingdoms, a war where entire families faced one another, a war where revered teachers stood against their most beloved students, a war where grandparents fought against their precious grandchildren. This was a battle for the ages, a battle of dharma against adharma. The Bhagavad Gita starts as a quiet conversation between two friends on a battlefield. And that conversation transforms into an exchange between God Supreme, Jagat Guru Sri Krishna Paramatma, and his beloved devotee Sri Arjuna of the Pandavas. With it, it reveals the divine and timeless truths and how one must always follow the path of dharma. And supporting them, we have another 1,000 alumni from previous batches. Batch 10, Dasha in Sanskrit. Just like the Dasha avatars of Sri Mahavishnu, where each avatara is simply Madhuram, captivating in its own way. Each batch of Mahayajna has led to this batch 10's Mahayajna, beautiful in its own way. 10 also reminds us of the 10th skanda of the Srimad Bhagavatam, one of the major Puranas of Hinduism. And just as the Gita distills the essence of the Upanishads, the Bhagavatam's 10th skanda, comprised of 90 chapters, contains the entire essence of the Bhagavatam. Now, how blessed are we that Sri Datta Prabhu has brought this experience of
धातराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानागतायिनः तस्मान्नार्हा वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयाद्य सुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धातराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु का बुद्धिः एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम् यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः व्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का विनाशिनं नित्यं य एनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्म बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थिरप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितदीप्तिं प्रभाषेत किमासीद व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थिरप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थिरधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा सम्मरते कायम् कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता क्रोधात् भवति सम्मोहः
विभ्रंशात् बुद्धिनाशः बुद्धिनाशात्